हरेः वां सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यधिष्ठदशां गुणं पुरुष एवेदगं सर्वं यद्भूतं यच्छभव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽध्यायागुच्छपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वपदेः पुरुषः पादो स्नेहाबभात् पुनः ततो विश्वं यक्रामद् शासनानसने अभिः तस्मात् विराडजायत विराजो अधिपुरुषः सजातो वध्यरिच्यत पश्चाद्भूमिमदोः पुरः यत्पुरुषेण अंशा देव यज्ञमदन्वत नोन्द्रविहोदारा आसते दीर्घमायुः सविता वस्याद सविता पुरुस्ता सवितो धरात्ता सवितो धरात्ताद् सवितारसुमतु सर्वधा सवितानो रासदां दीर्घमायुः नवो नवो भवति जायमानोनां केतुर्ससामे चक्रे भागं देवेभ्यो विदधात् ध्यायन्त चन्द्रमा तिरति दीर्घमायुः विद्युन्नयापदं तेन विद्योर्धनं ते मे अवधाकाम्यानि जनिष्ठो अपोनर्यसृजात पूर्वसे स्थिरति दीर्घमायुः शतं ये एव शरदो वर्धमानः शतं ये एवन्तान् शतमुपसन्तान् शतमिन्द्राग्ने सविता बृहस्पतिः शतायुष अभिषेकम् अपल्लमेलयम् अभिषेकं पुनर्दुः अष्टो देवावसुमस्रोमया सज्जदस्रोः देवीरजरासुरविष्टाः ते यज्ञं पा पञ्चजनादिभिः ध्यातमजुदं धिनित्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदसः गर्भमेन प्रजाभूतां वै सम्भवगर्भमान् श्रियं वासय मे पुरे मातरं बद्धमारिणीम् आवस्रजन्तु सिद्धानि चित्रे तवसु मे गृहे यजदेवीं मातरं श्रियं अमृतमस्यान् यस्पैत्वकं सुकृते जातभेदो विलोकमद्धीकृतमस्योनम् अश्विनगं सपुत्रिणं भीरवन्तं गोवन्तकं प्रियं दशदे स्वस्ति नर्यप्रजामे गोपायाम्